सप्तति सदस्यात्मिकायै दिल्ली विधानसभायै छन्दाकलरं वर्तते अद्य प्रातः अष्टवादनात् सायं षड्वादनं यावत् मतदानम् अनुष्ठास्यते शांतिपूर्ण मतदानाय निर्वाचनायोगेन सर्वः सज्जताः सम्पूरिताः मंगलवासरे मतगणना भविता चीनदेशे कोरोना विषाणु संक्रमणस्य प्रकोपः यथावस्थमेव प्रवर्तते अद्यावधि 37,600 जनाः कालग्रासी भूताः भारतं कोरोना वारणाय वर्तते सन्नद्धं केरले 3 प्रकरणानां पुष्टिः प्रशासनं स्थितिं समीक्षयत् अस्ति चतुर्दिवसव्यापिन्यां भारतयात्रायां वर्तते श्रीलंकादेशीयः प्रधानमंत्री महिंदा राजपक्षे अद्य भविष्यति औपचारिकं स्वागतम् राष्ट्रपतिना प्रधानमंत्रिणा विदेशमंत्रिणा साकं द्विपक्षीय चर्चा विधास्यति प्रधानमंत्रिणा मोदिना बोडो संधि असम राज्यस्य विकासाय शान्त्यै महत्वपूर्ण पदक्षेपत्वेन प्रतिपादितः उक्तं च जनसहयोगेनैव स्थायित्वेन शान्तिमार्गः प्रशस्तः उग्रवादिनः शस्त्रमोचनाय समाहूताः भारत न्यूजीलैंड दलयोर्मध्ये तिसृणाम् एकदिवसीय स्पर्धा मालिकायाः द्वितीया स्पर्धा अद्य ऑकलैंडे स्पर्धिष्यते भारताय महत्वपूर्णा वर्तते इयं स्पर्धा न्यूजीलैंडोपि श्रृंखला जेतुम् अवतरिष्यति क्रीडांगणे अभिवादये अहमस्मि यशि भारद्वाजः अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः सप्तति सदस्यात्मिकायै दिल्ली विधानसभायै छन्दाकलनम् अद्य विधीयते प्रातः अष्टवादनात् आरभ्य सायं षड्वादनं यावत् मतदानम् अनुष्ठास्यते मतदान प्रतिशतं संवर्धनाय निर्वाचनायोगेन विशेष व्यवस्थाः कृताः सन्ति सुरक्षा व्यवस्था अपि सुदृढाः वर्तन्ते अवधेयमस्ति यत् दिल्ली विधानसभायै आहत्य प्रायः 1.25 कोटि मतदातारः सन्ति येषु प्रायः 15 लक्ष मतदातारः 18 तः 19 वयोवतिनः सन्ति 270 प्रत्याशिनः निर्वाचने योत्स्यन्ते सुरक्षायै केन्द्रीय सशस्त्रारक्षिबलस्य 90 सैन्यगुल्माः सन्ति मतगणना मंगलवासरे भविता दिल्ली विधानसभायै मतदानम् अद्य अनुष्ठीयते एतन्निध्याय के बिन्दवः मतदातृरूपेण ज्ञातव्यः तज्जानीमः यथा मतदातृसूच्यां स्वीयं विवरणं मतदातृकेन्द्रं स्वीयनिर्वाचनक्षेत्रीयाः प्रत्याशिनः च ज्ञातव्याः एतादृशाः सर्वाः सूचनाः मतदाता साहाय्य चरणिष्णुतन्त्रे अथवा www.nsvp.in इत्यस्मिन् अन्तर्जालीये पटले सन्ति उपलब्धाः मतदातारः सूचनायै मतदातृ साहाय्य संख्यायाः 1950 इत्यस्य प्रयोगं कर्तुं शक्नुवन्ति एतदतिरिच्य मतदानकेन्द्रेषु दूरवाण्यै अनुमतिः नैव वर्तते अपि च मतदातारः निर्वाचनाय 12 वैधपत्राणां प्रयोगं कर्तुं शक्नुवन्ति यथा मतदाता अभिज्ञानपत्रं पारगमनपत्रं यातायातानुमतिपत्रं पैनपत्रं आधारपत्रं स्वास्थ्यपत्रम् इत्यादीनां प्राशासकीयपत्राणां प्रयोगं कर्तुं शक्यते अवधेयमस्ति यत् मतदानाय मतदातृसूच्यां नाम आवश्यकः वर्तते अतः मतदातृसूची अवश्यमेव अवलोकनीया चीनदेशे कोरोना विषाणु संक्रमणं निरन्तरं वर्धतेतराम् अधुनावधि चीने 37,600 जनाः कालकवलीभूताः विश्वे नैकेषु देशेष्वपि अस्य संक्रमणस्य प्रभावः दृश्यते संक्रमण निवारणाय प्रयासाः जवीयस्यागत्या प्रचाल्यन्ते भारतेऽपि कोरोना संक्रमणं सम्मुखीकर्तुं सर्वाः सज्जताः कृताः सन्ति केन्द्रप्रशासनं राज्यप्रशासनं च अस्य निवारणाय वर्तते कटिबद्धम् प्रशासनेन केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रिणः आध्यक्ष्ये एकः समूहो विनिर्धारितः यो हि अखिलेऽपि देशे कोरोना संक्रमण स्थितिम् अवलोकयिष्यति केन्द्रीय स्वास्थ्य सचिवेन प्रीति सुदनेन प्रकरणेऽस्मिन् राज्याणां केन्द्रशासित प्रदेशानां च स्वास्थ्य सचिवैः सह दृश्य श्रव्य माध्यमेन कोरोना संक्रमणं सम्मुखीकर्तुं सज्जता समीक्षिता
श्रीलंका देशीय प्रधानमंत्री महिंदा राजपक्षे चतुर्दिवसात्मिकायै राजकीय यात्रायै ह्यः सायं दिल्लीं सम्प्राप्तः। असौ अद्य प्रधानमन्त्रिणा नरेन्द्र मोदिना साकं वार्ताः सम्पादयिष्यति, अपि च राष्ट्रपतिना श्री रामनाथ कोविन्देन सह मेलनं करिष्यति। यात्रावसरे उभाभ्यां देशाभ्यां व्यापार रक्षा सामुद्रिक सुरक्षा सहयोगं समेत्य नैकेषु महत्वपूर्ण विषयेषु चर्चा भविष्यति। विदेश मंत्री डॉक्टर सुब्रह्मण्यम जयशंकरोपि श्रीलंका देशीय प्रधानमंत्रिणं मेलिष्यति। अवधेयमस्ति यत् श्रीलंका देशीय मंत्रिणां उच्चस्तरीयं शिष्टमण्डलम् अपि प्रधानमन्त्रिणा राजपक्षे वर्येण साकं समागतं वर्तते। महिंदा राजपक्षे वर्यस्य श्रीलंका देशीय प्रधानमन्त्रित्वेन इयं प्रथमा विदेशयात्रा वर्तते। प्रधानमन्त्रिणा नरेन्द्र मोदिना असमराज्यं समेत्य अन्य पूर्वोत्तर राज्यीयाः जनाः समाश्वासिताः यत् नागरिकता संशोधन विधेयकारणात् न कोऽपि जनः अवैधरूपेण अस्मिन् क्षेत्रे स्थास्यति। कोकराझारे एकं जनसभां सम्बोधयता प्रधानमन्त्रिणा प्रोक्तं यत् नागरिकता संशोधन विधे विषये भ्रान्तिः प्रसार्यते नैतत् सत्यम्। तेनोक्तं यत् सर्वे विकासोन्मुखिनः भवेयुः, एतदेव ध्येयं भवितव्यम्। प्रधानमन्त्रिणा निगदितं यत् केन्द्र प्रशासनस्य प्रयासैः विगत पञ्चवर्षेषु पूर्वोत्तर क्षेत्रेषु अन्यतमा प्रगतिः जाता। प्रधानमन्त्रिणा सभायां विकासेन विश्वासः, एकं भारतं श्रेष्ठं भारतं इत्येताभ्याम् उद्घोषाभ्यां जीवने नवपदक्षेपाय जनाः समाहूताः। ऑल बोडो स्टूडेंट्स यूनियन, नेशनल डेमोक्रेटिक फ्रंट ऑफ बोडोलैंड, उससे जुड़े तमाम युवा साथियों, बीटीसी के चीफ चिहग्रामा माहिलारे जी और असम सरकार की प्रतिबद्धता, आप सब न सिर्फ मेरी तरफ से अभिनंदन के अधिकारी हैं लेकिन पूरे हिंदुस्तान की तरफ से अभिनंदन के अधिकारी हैं। आज 130 करोड़ हिंदुस्तानी आपको बधाई दे रहे हैं, आपका अभिनंदन कर रहे हैं, आपका धन्यवाद कर रहे हैं। प्रधानमन्त्रिणं मोदिनम् अभिलक्ष्य कांग्रेस नेतुः राहुल गांधिनः आपत्तिजनक वक्तव्य प्रकरणे संसदः अवरे सदने लोकसभायां ह्यः पुनरेकवारं तुमुल कोलाहलम् अभूत्। स्वास्थ्यमन्त्रिणा डॉक्टर हर्षवर्धनेन प्रश्नकालावधौ राहुल गांधिना एकं प्रश्नं प्रत्युत्तरता प्रधानमन्त्रिणम् अभिलक्ष्य तस्य प्रदत्त वक्तव्यं कट्वालोचितम्। कांग्रेस दलीयैः सदस्यैरपि सर्वात्मना विरोधः प्रकटीकृतः। प्रकरणेऽस्मिन् गतिरोधानन्तरं लोकसभाया कार्यजातं सम्पूर्णदिवसाय स्थगितम्। अखिलेपि विश्वे विवर्धितेन वैश्विक तापमानेन ऋतुविज्ञान वैज्ञानिकाः चिन्ताकुलाः वर्तन्ते। अंटार्कटिका महाद्वीपीयां एकस्यां प्रयोगशालायां 18.3 डिग्री सेल्सियस मितं तापमानं अंकितं, यद्धि पूर्वांकितेन तापमानेन 0.8 अधिकं अंकितं। इतः प्राक् अस्य शताब्दस्य 15 वर्षे तापमानं 17.5 डिग्री सेल्सियस मितं तापमानं अंकितं आसीत्। विश्व स्वास्थ्य संघटनेन निरन्तर विवर्धित तापमानं अभिलक्ष्य चिन्ता प्रकटिता अस्ति। भारत न्यूजीलैंड देशियोर मध्ये तिसृणाम् एकदिवसीय क्रिकेट स्पर्धा मालिकायाः द्वितीया स्पर्धा अद्य ऑकलैंडीये ईडेन क्रीडांगणे स्पर्धिष्यते। अवधेयमस्ति यत् प्रथमस्पर्धायां न्यूजीलैंड देशः भारतं पराभूय श्रृंखलायां 0 विरुध्य एकांकेन अग्रत्वम् अभजत। न्यूजीलैंड अद्य श्रृंखलां जेतुं क्रीडांगणे अवतरिष्यति, अपरतः भारतं स्पर्धामिमां विजित्य श्रृंखलायां स्वीय प्रथम विजयाय कटिबद्धम् अस्ति। युवक्रीडकाः भव्यप्रदर्शनाय आशास्यन्ति। प्रियः दर्शकाः, वार्तावलीति साप्ताहिकस्य संस्कृत कार्यक्रमस्य नूतनांक प्रसारणम् अद्य सायं 7 डीडी न्यूज वाहिन्या विधास्यति। अस्य पुनः प्रसारणं श्वः मध्याह्ने 12 डीडी न्यूज वाहिन्यैव भविता। ज्ञान एक ही है, जैसे 2 और 2 4 होता है, तो उसको अरबी में कहें तो, संस्कृत में कहें तो,
तो दो और दो चार ही होगा। तद्वत् क्लेशश्च किल्बिषम्। गुरुकुल कांगड़ी विश्वविद्यालय हो सैषा अध्ययनानुसंधान स्थली यत्र डॉक्टर कृष्ण कुमार अग्रवाल हो सारस्वत साधनां कृत्वा आयुर्वेदालंकार इति अलंकारेण अलंकृतो भूत। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।